श्रीसमन्वितमव्ययं परमप्रकाशमगोचरं भेदवर्जितमप्रमेयमनन्तमाद्यमकल्मषं निर्मलं निगमान्तमव्ययमप्रतर्क्यमबोध्यकं प्रातरेव हि मानसि गुरुपादुकाद्वयमाश्रये। नादबिन्दुकलात्मकं दशनादभेदविनोदकं मन्त्रराजविराजितं निजमण्डलान्तरभासितं पञ्चवर्णमखण्ड अद्भुतमाधिकारणमच्युतं प्रातरेव हि मानसि गुरुपादुकाद्वयमाश्रये। व्योमवद्बहिरन्तरस्थितमक्षरं निखिलात्मकं केवलं परिशुद्धमेकमजन्महि प्रतिरूपकं ब्रह्मतत्त्वविनिश्चयं निरतानुमोक्षसुबोधकं प्रातरेव हि मानसि गुरुपादुकाद्वयमाश्रये। बुद्धिरूपमबुद्धिकं त्रितयैककूटनिवासिनं निश्चलं निरतप्रकाशमनेकवर्णम् अरूपकं पश्चिमान्तरखेलनं निजशुद्धसंयमिगोचरं प्रातरेव हि मानसि गुरुपादुकाद्वयमाश्रये। हृद्गतं विमलं मनोज्ञविभासितं परमाणुकं नीलमध्यसुनीलसन्निभमादिबिन्दुनिजांशुकं सूक्ष्मकर्णिकमध्यमस्थितविद्युदादिविभासितं प्रातरेव हि मानसि गुरुपादुकाद्वयमाश्रये। पञ्चपञ्चहृषीकदेहमनोचतुष्टयसंस्मरं पञ्चभूतसकामषट्कसमीरशब्दमभेदकं पञ्चकोशगुणत्रयादिसमस्तधर्मविलक्षणं प्रातरेव हि मानसि गुरुपादुकाद्वयमाश्रये। पञ्चमुद्रसुलक्ष्यदर्शनभावमात्रनिरूपणं विद्युदादिदगद्धगद्धितमोदवर्धनवर्धनं चिन्मुखान्तरवर्तिनं सदसद्विलाससमायकं प्रातरेव हि मानसि गुरुपादुकाद्वयमाश्रये। पञ्चवर्णरुचिर्विचित्रविशुद्धतत्त्वविचारणं चन्द्रसूर्यचिदग्निमण्डलमण्डितं घनचिन्मयं चित्कलापरिपूर्णमन्तरचित्समाधिनिरूपणं प्रातरेव हि मानसि गुरुपादुकाद्वयमाश्रये। हंसनादमखण्डनादमनेकवर्णमरूपकं शब्द
दजालमयं चराचरजन्तुदेहनिवासिनं चक्रराजमनाहतोद्भवमेकवर्णमतः परं प्रातरेव हि मानसि गुरुपादुकाद्वयमाश्रये। जन्मकर्म विलीनकारणहेतुभूतमभूतकं जन्मकर्म निवारकं रुचिपूरकं भवतारकं नामरूपविवर्जितं निजनायकं शुभदायकं प्रातरेव हि मानसि गुरुपादुकाद्वयमाश्रये। तप्तकाञ्चन दीप्यमानमघाणुरूपमरूपकं चन्द्रिकान्तरतारकेव समुज्ज्वलं परमं पदं नीलनीरदमध्यमस्थितविद्युदावलिभासितं प्रातरेव हि मानसि गुरुपादुकाद्वयमाश्रये। स्थूलसूक्ष्मसकारणान्तरखेलनं परिपालनं विश्वतैजसप्रज्ञचैतसमन्तरात्मनिजस्थितं सर्वकारणमीश्वरं नितिलान्तरालविहारिणं प्रातरेव हि मानसि गुरुपादुकाद्वयमाश्रये। प्रातरेव हि मानसि गुरुपादुकाद्वयमाश्रये। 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 खण्डसैन्यवधोद्युक्तशक्तिविक्रमहर्षिता विद्यापराक्रमाटोपनिरीक्षणसमुत्सुका भण्डपुत्रवधोद्युक्तबाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचितविशङ्कवततोषिता विशुक्रप्राणहरणा वाराही वीर्यनन्दिता कामेश्वरमुखालोककल्पितश्रीगणेश्वर महागणेशनिर्विघ्नविघ्नयन्त्रप्रहर्षिता भण्डासुरेन्द्रनिर्मुक्तशस्त्रप्रत्यस्त्रवर्षिणी कराङ्गुलिनकोत्पन्ननारायणदशाकृतिः महापाशुपदास्त्राग्निविदग्धासुरसैनिका सर्वलोकवशङ्करी सर्वार्धदात्री सावित्री सच्चिदानन्दरूपिणी देशकालपरिच्छिन्न सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपाधिविनिर्मुक्ता सदा शिवपतिव्रता साम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराध्यां यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये विष्णुनामसहस्रस्य वेदव्यासो महामुषिः छन्दोनुष्टुप्तदा देवो भगवान् देवकीसुतः अमृतां शुद्धवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाजनयन्तस्य साङ्ख्यद्देवि निरुञ्जते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णो दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां शुद्धवो भानुरिति बीजम् देवकीनन्दन स्रष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः शङ्खबृन्नङ्गकी चक्रीति कीलकम् शार्ङ्गदम्बागदाधर इत्यस्त्रम् तदाङ्गपाणिरक्षो Our successes.
silently keep praying. अखंड मंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः. Let all the desires, fears, achievements, accomplishments, failures and successes be offered at the lotus feet of the Adi Guru, Vyasa Bhagavan, and the whole Guru Parampara, right from Dakshinamurti. Let the breath go naturally without any effort. Whatever awakens within you shall awaken only through your grace. In the right measure, at the right time, for the welfare of all, for the Loka Kalyana. Visualize the feet of the Guru Gita teaches that the Guru is the revealer of the truth. Even the classical yoga texts describe purification, steadiness, and disciplined practice as the foundation of deeper experiences. Traditional shastras, they caution us against chasing extraordinary experiences. The safest and deepest transformation comes through surrender, ethical living, and Guru grace the mantra and sustained sadhana. Let us remove the thoughts of seeking visualizations or visions. Let us not even seek sensations. Let us not seek powers. Let us always seek only the purity of the heart, stability of the mind, humility, and love for the Almighty, and a selfless service within your limitations. When this bosom Kundalini is no longer just an energy to be awakened. It is recognized as the divine consciousness within, revealing itself through the Guru's compassion and grace. This is not one day that we celebrate the Shuddhi. Chittasya suddhaye karma natu vastupalabdhaye vastu siddhir vicharena naginchit karma kotibhi. Vivek Chudana. Now selfless action purifies the ego and meditation purifies the mind. When the heart is pure, the ego is transparent and the mind is still. Do you know what remains? Is nothing other than experience. You become the experience. And it is wisdom. That is the form of the Guru
the Vedavyasa Bhagavan. That is the reason why even Bhagavad Gita tells us, Bhaktya Mam Abhijanati. Through devotion, anyone can attain. One truly knows me. Devotion. The Guru's form is the foundation of the meditation. The Guru's feet are the foundation of worship. The Guru's words are the foundation of mantra. The Guru's grace is the foundation of liberation. On this Vyasa Guru Purnima, let us not just offer flowers at the Guru's feet. Let us offer our pride that has never been helped. Let us offer all our fears. Let us offer all our desires. And let us offer all our opinions. Offer even your own self who believes that you are the doer. And that is the highest Guru Dakshina. That is the highest Guru Dakshina. May Bhagavan Vedavyasa bless us with the discrimination and discernment. May the Guru Parampara bless us with steadfastness. May our hearts overflow with the devotion, and let our hands become instruments of that selfless service. Let our సాక్షాత్తు ఆదియోగైనటువంటి దక్షిణామూర్తి పరమేశ్వరుడే గురుస్వరూపంలో వచ్చారు. అలా వచ్చినటువంటి మొట్టమొదటి మహాపురుషులలో వేదవ్యాసుల వారు మనం చెప్పుకోదగినటువంటి వారు. అటువంటి వేదవ్యాస గురు పూర్ణిమ నాడు నిత్య జీవితంలో మనం ఎదుర్కొంటున్నటువంటి కర్మబద్ధవశం చేత ఉన్నటువంటి అనేకమైనటువంటి సుఖ దుఃఖాలు రెండు, భయాందోళనలు, ఇవన్నీ కూడా అవన్నీ లేనటువంటివే. అవి లేవు అని ఎలా తెలుసుకోవాలి అంటే ఆ పరమాత్మతత్వాన్ని, గురుతత్వాన్ని సమర్పణాభావంతో ఆశ్రయించడం. దాని అర్థం గురువు తన అదుపులోకి తీసుకోవటమా మనల్ని? కాదు. మన అదుపులో లేనటువంటి మన మనస్సు యొక్క ఆలోచనల్ని నిర్మూలన చేసేటువంటి సాధన. అటువంటి సమాప్తి జాలితలచి జ్ఞానమొసగి దీనుడనను కాపాడగా, జాలితలచి జ్ఞానమొసగి దీనుడనను కాపాడగా, ఉపకార గుణాలయవై ఉన్నావు గదే. When nothing works, something intelligence. What is the use?